नारायण परो ज्योतिरात्मा नारायण परः नारायण परो ब्रह्मतत्त्वं नारायण परः नारायण परो ध्याता ध्यानं नारायण परः यच्चकिञ्चित् सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्य अनन्तमङ्गेकं तमुद्रेन्दं विष्णुः पद्मपोषपदेकाशं हृदयव्यापितोमुखं नारायणाद्यां दृष्टते ज्ञानमालाकुलं भार्ये विशुच्याय तन्मः आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वेदपर्णपामायतनम् आयतनवान् भवति यो वैश्यपरायतनं वेद आयतनवान् भवति आपो वै वैश्यपरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्य आयतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति एवं वेद योपात्मनामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति चिन्तयित्वापरमाहुः कार्येत्येकपरायणम् एको यद्धारयद्देवः रेधतशिरोदर्शि उभे वाराविश्वापरमाहुः अन्तराद्दीप्तिरुच्यते त्रिपदार्धारयद्देवः यत्सृष्टो रेकवत्तं कातनुष्वपतनुष्व उत्तमाभवसम्भव आदित्ये चन्द्रवर्णानां यद्भमादि यत्पुमानो इतस्यक्तगं सूर्यगतं चन्द्रमसेरसङ्कुति वारादञ्जनया ग्रेव्यं एकोर्ध उच्यते पुरुषस्य विद्वसहस्राक्षस्य महादेवस्य धीमहि तन्नार्दप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नार्दप्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नार्दप्रचोदयात् तत्पुरुषाय विद्महे चक्षुण्डाय धीमहि तन्नार्दप्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखप्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडप्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे ज्येष्ठचक्षुष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात्
प्रचोदयात् भास्कराय विद्महे महाधिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे नीलाय धीमहि तन्नो अग्नि प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सहस्रपरमा देवी सतमूला शताकुला सर्वमहल्मेकामुद्वादुष्प्रणासि काण्डा परोहन्ते परुषपरि देवानो दो मेघतनु सहस्रेण सतेन च या सतेन पतुनोटि सहस्रेण विरोहसे तस्यास्ते देवीष्टके विदेम हविषा वयम् अश्वक्रान्ते विष्णुक्रान्ते वसुधा शिरसाधारिष्यामि तस्मां पदे पदे जातवेदसे सुनवाम सोमपराधि यतोदितः दिवेदः सनमवर्षतुर्गान् विश्वानावे सन्नं धृतादगे तामग्युरनां तपसाद्बलं देवे योचने कपितरे दुर्गां देवी कुंसरं वज्ये सुतरसुतरसे नमः अग्ने तुमारयामयोस्वां सर्वसिद्धदुर्गां विश्वा कोष्ठरूपे भवाय कलयाय संयोः विश्वानिनो दुर्गः जातवेदः सिन्धुर्ननावादृतादिवशे अग्ने ब्रह्मणसाकुडानो स्वाकमोज्जवितातमोना सुतनानितं सामानमुग्रमुग्रें ब्रह्मदासात् सर्वपञ्चदुर्गाः प्रत्रोक्षमेध्योद्भरेशनाथः सानुव्यससर्गे साञ्चाग्नेन नमोपुत्रयस्वासर्वसर्वभयस्वा गाभिर्दक्षमैजयतिमन्दरे नागसृष्टं संसारवैषणीं लोकहिमालिन्दा कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् राजाय प्रसयसाहिने नमो ब्रह्मये श्रवणाय कुर्महे तमेकान् कामकामाय मह्यं कामये श्रवणोदधातु वेदाय वैश्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरुषो नमः अन्यस्सर्वभूतेषु भायामि समूर्तिषु तं मेत्यस्त्वं वशक्कारस्त्वमिन्द्रस्त्वं नरुदस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तं तदापाभोज्यो धीरसोमतं ब्रह्मभूतोऽस्वरम् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्म शिवोमेन सुदासोम् यो वेदादोस्तर प्रोक्तो वेदान्ते च प्रतिष्ठः तस्य प्रकृतेन सर्वमहेश्वरः ईश्वरी वेदोक्तसवर्णा मन्त्रपुष्पं समर्पयामि यानि काञ्च पापानि जन्मान्तरकृतानि च